नमः। ॐ भूताय नमः। ॐ दक्षाय नमः। ॐ मत्तक्षाय नमः। ॐ दुदप्रिय नमः। ॐ अग्निगर्भश्री नमः। ॐ इन्द्रस्पृते नमः। ॐ वाणीप्रदाय नमः। ॐ सर्वशक्तिप्रदाय नमः। ॐ सर्वदात्मे नमः। ॐ सर्वगरीप्रिय नमः। ॐ षष्ठिकर्त्रे नमः। ॐ देवाय नमः। ॐ मलयकाक्षुताय नमः। ॐ शिवाय नमः। ॐ सुप्ताय नमः। ॐ बुद्धिप्रियाय नमः। ॐ शान्ताय नमः। ॐ ब्रह्मचारिणे नमः। ॐ गजाय नमः। ॐ वक्रतुण्डाय नमः। ॐ द्वैमात्रे नमः। ॐ एकदन्ताय नमः। ॐ चतुर्भागवे नमः। ॐ चतुराय नमः। ॐ शक्तम्बे नमः। ॐ भरे नमः। ॐ मूषिकवाहनाय नमः। ॐ पाशाङ्कुराय नमः। ॐ शण्डाय नमः। ॐ गुणनीताय नमः। ॐ निरन्तराय नमः। ॐ अकल्मजाय नमः। ॐ श्रियं सिद्धाय नमः। ॐ सिद्धान्तरपदपूजाय नमः। ॐ मीठाप्रदाय नमः। ॐ सात्विन्ये नमः। ॐ शङ्करण्ये नमः। ॐ उग्रकराय नमः। ॐ एकदन्ताय नमः। ॐ चतुराय नमः। ॐ शक्तिम्बे नमः। ॐ हरे नमः। ॐ मृजम्बाय नमः। ॐ मृजम्बाय नमः। ॐ सर्वसिद्धिप्रदाय नमः। सिद्धिवृत्तम्बिकाधमेत श्रीमहागणपते नमः। समर्पयामि। ॐ शिवाय नमः। ॐ महेश्वराय नमः। ॐ सम्भवे नमः। ॐ विघ्नाग्ने नमः। ॐ शशिशेखराय नमः। ॐ वामदेवाय नमः। ॐ विरूपाक्षाय नमः। ॐ कपर्त्रे नमः। ॐ नीलाग्ने नमः। ॐ शङ्कराय नमः। ॐ शूलपाणिने नमः। ॐ कृपाग्ने नमः। ॐ विष्णुवल्लभाय नमः। ॐ शिवविष्ठाय नमः। ॐ अम्बिकानाथाय नमः। ॐ श्रीकण्ठाय नमः। ॐ भक्तवत्सलाय नमः। ॐ भवाय नमः। ॐ सर्वाय नमः। ॐ त्रिनेकेशे नमः। ॐ शिशिकण्ठाय नमः। ॐ शिवप्रियाय नमः। ॐ उग्राय नमः। ॐ कामिने नमः। ॐ कामराय नमः। ॐ मन्दकासुताय नमः। ॐ गङ्गाधराय नमः। ॐ लललाक्षाय नमः। ॐ कालकालाय नमः। ॐ कर्मणे नमः। ॐ भीमाय नमः। ॐ परमेश्वराय नमः। ॐ मृगवाण्ये नमः। ॐ छठोदराय नमः। ॐ कैलासवाहिन्ये नमः। ॐ कवचे नमः। ॐ कठोराय नमः। ॐ त्रिभुङ्गाय नमः। ॐ ऋषिङ्गाय नमः। ॐ पस्पेदुर्गाय नमः। ॐ शामप्रियाय नमः। ॐ ईश्वराय नमः। ॐ त्रिमूर्ति नमः। ॐ मनीश्वराय नमः। ॐ अप्रदाय नमः। ॐ सोमसूर्यक्लोजे नमः। ॐ सोमाय नमः। ॐ पञ्चवक्त्राय नमः। ॐ पञ्चावते नमः। ॐ सदाशिवाय नमः। ॐ विश्वेश्वराय नमः। ॐ वीरभद्राय नमः। ॐ गिरिजाय नमः। ॐ गिरिजाय नमः। ॐ दक्षत्पराय नमः। ॐ वरहराय नमः। ॐ परमेश्वराय नमः। ॐ भवाय देवाय नमः। ॐ सर्वाय देवाय नमः। ॐ ईशान देवाय नमः। ॐ पशुपते देवाय नमः। ॐ रुद्राय देवाय नमः। ॐ रुद्राय देवाय नमः। ॐ भीमाय देवाय नमः। ॐ मगधो देवाय नमः। श्री मीनाक्षी सुन्दरेश्वराय नमः। समर्पयामि। हरिः ओम्। ॐ महासुङ्कल्ये नमः। ॐ सुन्दत्ने नमः। ॐ भुवनेश्वरी नमः। ॐ एकाश्री नमः। ॐ एकरूपिणी नमः। ॐ महामायी नमः। ॐ दैवी नमः। ॐ पराशक्ति नमः। ॐ परमेश्वरी नमः। ॐ भद्रकाली नमः। ॐ भक्तिप्रिय नमः। ॐ नारायणी नमः। ॐ वीरण्णी नमः। ॐ मनोरमण्णी नमः। ॐ सर्वमङ्गलहारिणी नमः। ॐ सर्वदुर्गणवत्नी नमः। ॐ पावनाशिनी नमः। ॐ विद्यरूपिणी नमः। ॐ ईशाशक्ति क्रियाशक्ति ज्ञानाशक्ति स्वरूपिणी नमः। ॐ महारूपिणी नमः। ॐ मकानन्द शकानन्दप्रिय नमः। ॐ अष्टद्भारिणी नमः। ॐ वैष्णवी नमः। ॐ शङ्खचक्रधारिणी नमः। ॐ ज्वालिनी नमः। ॐ महादेवी नमः। ॐ आनन्दाय नमः। ॐ भैरवी नमः। ॐ पावनाशिनी नमः। ॐ त्रिशूलिनी नमः। ॐ त्रिपुरसुन्दर्यै नमः। ॐ महारूपिणी नमः। ॐ वैष्णवी नमः। ॐ वैष्णवी नमः। ॐ शङ्खचक्रधारिणी नमः। ॐ महारूपिणी नमः। महाभैरवी नमः। ॐ देवदाय नमः। ॐ अखिलाण्डकोटिब्रह्माण्डनायिनी नमः। ॐ सद्गण्ये नमः। ॐ महिषासुरणी नमः। ॐ देवदाय नमः। ॐ शिवरूपिणी नमः। ॐ पुण्यरूपिणी नमः। ॐ पुरारण्ये नमः। ॐ कुमारिणी नमः। ॐ दुर्गाय नमः। ॐ ज्वालाय नमः। ॐ वैष्णवी नमः। ॐ भवस्त्रिदेवी नमः। ॐ सर्वश्री नमः। ॐ ईशानदेवी नमः। ॐ पदुरे देवी नमः। ॐ रुद्रस्य देवी नमः। ॐ रुद्रस्य देवी नमः। ॐ भीमस्य देवी नमः। ॐ मगधो देवी नमः। श्री राजराजेश्वरी नमः। ललिताम्बिके नमः। श्री गोमत्तम्बिके नमः। मीनाक्षम्बिके नमः। समर्पयामि। ॐ ॐ तन्ताय नमः। ॐ गुहाय नमः। ॐ षण्मुखाय नमः। ॐ बालनेत्रसुताय नमः। ॐ प्रवे नमः। ॐ पिङ्गलाय नमः। कुमाराय नमः। ॐ कृत्तिकासुलवे नमः। ॐ शिखिवागिने नमः। ॐ तुषप्रजाय नमः। ॐ उदनेत्राय नमः। ॐ शक्तिराय नमः। ॐ कुमाराय नमः। ॐ गौरीधारिणे नमः। ॐ सेनाज्ञे नमः। ॐ अग्निजन्मे नमः। ॐ शिवस्वामी नमः। ॐ गणस्वामी नमः। ॐ सर्वस्वामी नमः। ॐ जनार्दनाय नमः। ॐ असन्तशक्ति नमः। ॐ मनकाय नमः। अक्षयबलप्रदे नमः। ॐ ज्ञानशक्ति नमः। ॐ कार्तिकेयाय नमः। ॐ कार्कोटकाय नमः। ॐ चाण्मात्राय नमः। ॐ चाण्मात्राय नमः। ॐ कुक्कुटभुजाय नमः। ॐ मयूरवाहनाय नमः। ॐ गणस्वामी नमः। ॐ सर्वस्वामी नमः। ओम जनार्दनाय नमः। ओम असन्तशक्ति नमः। ओम मणगाय नमः। ओम अक्षय्यबलप्रिय नमः। ओम ज्ञानशक्ति नमः। ओम सुब्रह्मण्याय नमः। ओम गुहाय नमः। ओम गुहप्रिय नमः। ओम ब्राह्मणाय नमः। ओम ब्राह्मणप्रियाय नमः। ओम वंशवृत्तिकराय नमः।